ॐ वासुदेवेन्द्र योगीन्द्रं नत्वा ज्ञानप्रदं गुरुं मुमुक्षूणां हितार्थाय तत्त्वबोधोऽभिधीयते। साधन चतुष्टय संपन्नाधिकारिणां मोक्ष साधन भूतं तत्व विवेक प्रकारं वक्ष्यामः। साधन चतुष्टयं किं नित्यानित्य वस्तु विवेकः इहामुत्रार्ध फल भोग विरागः समाधि षट्क संपत्तिः मुमुक्षुत्वं चेति। नित्यानित्य वस्तु विवेकः कः नित्यवस्त्वेकं ब्रह्म तद्व्यतिरिक्तं सर्वमनित्यम् अयमेव नित्यानित्यवस्तु विवेकः। विरागः कः इह स्वर्ग भोगेषु इच्छाराहित्यं शमादि साधन संपत्तिक्क शमोदमौ परमस्तितिक्षा श्रद्धा समाधानं चेति। शमः कः मनोनिग्रहः दमः कः चक्षुरादि बाह्येन्द्रिय निग्रहः उपरमः कः स्वधर्मानुष्ठानमेव। तितिक्षा का शीतोष्ण सुख दुःखादि सहिष्णुत्वं श्रद्धा कीदृशी गुरु वेदांत वाक्यादिषु विश्वासः श्रद्धा। समाधानं किं चित्तैकाग्रता मुमुक्षुत्वं किं मोक्षो मे भूयात् इति इच्छा। एतत् साधन चतुष्टयं ततः तत्त्व विवेकस्याधिकारिणो भवन्ति। तत्त्व विवेकः कः आत्मा सत्यं तदन्यत् सर्वं मिथ्येति। आत्मा कः स्थूल सूक्ष्म कारण शरीरात् व्यतिरिक्तः पंचकोशातीतः सन् अवस्थात्रय साक्षी सच्चिदानंद स्वरूपः सन् यस्तिष्ठति स आत्मा। स्थूल शरीरं किं पंचीकृत महाभूतैकृतं सत्कर्मजन्यं सुख दुःख भोगायतनं शरीरम् अस्ति। जायते वर्धते विपरिणमते अपक्षीयते विनश्यतीति षड्विकारवदेतत् स्थूल शरीरम्। सूक्ष्म शरीरं किम् अपंचीकृत महाभूतैकृतं सत्कर्मजन्यं सुख दुःख भोग साधनं पंच ज्ञानेन्द्रियाणि पंच कर्मेन्द्रियाणि पंच प्राणादयः मनश्चैकं बुद्धिश्चैका एवं सप्तदशलाभिः सह यत्तिष्ठति तत् सूक्ष्म शरीरम्। श्रोत्रं त्वक्चक्षुरसनाघ्राणम् इति पंच ज्ञानेन्द्रियाणि श्रोत्रस्य दिग्देवता त्वचो वायुः चक्षुषः सूर्यः रसनाया वरुणः घ्राणस्य अश्विनौ इति ज्ञानेन्द्रिय देवता। श्रोत्रस्य विषय शब्द ग्रहणं त्वचो विषय स्पर्श ग्रहणं चक्षुषो विषय रूप ग्रहणं रसनाया विषय रस ग्रहणं घ्राणस्य विषय गंध ग्रहणं इति। वाक्पाणिपाद पायूपस्थानीति पंच कर्मेन्द्रियाणि वाचो देवता वह्निः हस्तयोरिन्द्रः पादयोर्विष्णुः पायोर्मृत्युः उपस्थस्य प्रजापतिः इति कर्मेन्द्रिय देवता। वाचो विषय भाषणं पाण्योर्विषय वस्तुग्रहणं पादयोर्विषय गमनं पायोर्विषय मलत्यागः उपस्थस्य विषय आनंद इति। कारण शरीरं किम् अनिर्वाच्यानाद्य विद्यारूपं शरीरद्वयस्य कारणमात्रं सत्स्वरूपाज्ञानं निर्विकल्पकरूपं यदस्ति तत्कारण शरीरम्। अवस्थात्रयं किम् जाग्रत् स्वप्न सुषुप्त्यवस्था। जाग्रदवस्था का श्रोत्रादि ज्ञानेन्द्रियैः शब्दादि विषयैश्च ज्ञायते इति यत् सा जाग्रदवस्था। स्थूल शरीराभिमानी आत्मा विश्व इत्युच्यते। स्वप्नावस्था का स्वप्नावस्था केति चेत् जाग्रदवस्थायां यद्दृष्टं यत्श्रुतं तज्जनितवासनाय निद्रा समये यः प्रपंच प्रतीयते सा स्वप्नावस्था। सूक्ष्म शरीराभिमानी आत्मा तैजस इत्युच्यते। अतः सुषुप्त्यवस्था का अहं किमपि न जानामि सुखेन मया निद्र अनुभूयता इति सुषुप्त्यवस्था। कारण शरीराभिमानी आत्मा प्राज्ञ इत्युच्यते। पंचकोशाक्के अन्नमय प्राणमय मनोमय विज्ञानमय आनंदमयश्चेति।
अन्नमयः अन्नरसेनैव भूत्वा अन्नरसेनैव वृद्धिं प्राप्य अन्नरूप पृथिव्यां यद्विलीयते तदन्नमय कोश स्थूल शरीरं प्राणमयः प्राणाद्य पंचवायवः भागादीन्द्रिय पंचकं प्राणमय कोशः मनोमयः मनश्च ज्ञानेन्द्रिय पंचकं मिलित्वा यो भवति स मनोमय कोशः विज्ञानमयः बुद्धि ज्ञानेन्द्रिय पंचकं मिलित्वा यो भवति स विज्ञानमय कोशः आनंदमयः एकमेव कारण शरीर भूत अविद्यास्थमलिन सत्वं प्रियादिवृत्ति सहितम् एतत् कोश पंचकं मदीयं शरीरं मदीया प्राणाः मदीयं मनश्च मदीया बुद्धिः मदीयं ज्ञानमिति स्वेनैव ज्ञायते तद्यदा मदीयत्वेन ज्ञातं कटककुण्डलगृहादिकं स्वस्मात् भिन्नं तथा पंचकोशादिकं स्वस्मात् भिन्नं मदीयत्वेन ज्ञातं आत्मा न भवति आत्मा तर्हिकः सच्चिदानंद स्वरूपः सत्किं कालत्रये अपि तिष्ठतीति सत् चित्किं ज्ञान स्वरूपः आनन्दकः सुख स्वरूपः एवं सच्चिदानंद स्वरूपं स्वात्मानं विजानीयात् अथ चतुर्विंशति तत्वोत्पत्ति प्रकारं वक्ष्यामः ब्रह्माश्रय सत्वरजस्तमो गुणात्मका माया अस्ति ततः आकाशः सम्भूतः आकाशाद्वायुः वायोस्तेजः तेजसः आपः आद्यत् पृथिवी एतेषां पंचतत्वानां मध्ये आकाशस्य सात्विकांशात् श्रोत्रेन्द्रियं सम्भूतं वायो सात्विकांशात् त्वगिन्द्रियं सम्भूतं अग्ने सात्विकांशात् चक्षुरिन्द्रियं सम्भूतं जलस्य सात्विकांशात् रसनेन्द्रियं सम्भूतं पृथिव्या सात्विकांशात् घ्राणेन्द्रियं सम्भूतं एतेषां पंचतत्वानां समिष्टि सात्विकांशात् मनोबुद्ध्यहंकार चित्तान्तःकरणानि सम्भूतानि संकल्प विकल्पात्मकं मनः निश्चयात्मका बुद्धिः अहंकर्ता अहंकारः चिंतन कर्तृचित्तम् मनसो देवता चंद्रमाः बुद्धे ब्रह्मा अहंकारस्य रुद्रः चित्तस्य वासुदेवः एतेषां पंचतत्वानां मध्ये आकाशस्य राजसांशात् वागीन्द्रियं सम्भूतं वायो राजसांशात् पाणीन्द्रियं सम्भूतं वह्ने राजसांशात् पादेन्द्रियं सम्भूतं जलस्य राजसांशात् बुधेन्द्रियं सम्भूतं पृथिव्या राजसांशात् उपस्थेन्द्रियं सम्भूतं एतेषां समिष्टि राजसांशात् पंचप्राणा सम्भूताः एतेषां पंचतत्वानां तामसांशात् पंचीकृत पंचतत्वानि भवन्ति पंचीकरणं कथम् इति चेत् एतेषां पंचभूतानां तामसांश स्वरूपम् एकमेकं भूतं द्विधा विभज्य एकमेकमर्धं पृथक् तूष्णीं व्यवस्थाप्य अपरमपरार्धं चतुर्धा विभज्य स्वार्धमन्येषु अर्धेषु स्वभाग चतुष्टय संयोजनं कार्यं तदा पंचीकरणं भवति एतेभ्यः पंचीकृत पंचमहाभूतेभ्यः स्थूल शरीरं भवति एवं पिंड ब्रह्माण्डयोरैक्यं सम्भूतम् स्थूल शरीराभिमानी जीवनामकं ब्रह्म प्रतिबिंबं भवति स एव जीवः प्रकृत्या स्वस्मात् ईश्वरं भिन्नत्वेन जानाति अविद्योपादिः सन् आत्मा जीवः इत्युच्यते मायोपादिः सन् ईश्वर इत्युच्यते एवं उपाधि भेदात् जीवेश्वर भेद दृष्टि यावत् पर्यन्तं तिष्ठति तावत् पर्यन्तं जन्म मरणादि रूप संसारो न निवर्तते तस्मात् कारणात् न जीवेश्वरयोर् भेद बुद्धि स्वीकार्याः ननु साहंकारस्य किंचिज्ञस्य जीवस्य निरहंकारस्य सर्वज्ञस्य ईश्वरस्य तत्त्वमसीति महावाक्यात् कथम् अभेद बुद्धि स्यात् उभयोः विरुद्ध धर्मक्रान्तत्वात् इति चेन्न स्थूल सूक्ष्म शरीराभिमानी त्वं पदलक्ष्यार्धः उपाधि विनिर्मुक्तं समाधि दशा संपन्नं शुद्ध चैतन्यं
त्वं पदलक्ष्यार्धः एवं सर्वज्ञत्वादि विशिष्टः ईश्वरः तत्पदवाच्यार्धः उपाधिशून्यं शुद्धचैतन्यं तत्पदलक्ष्यार्धः एवं च जीवेश्वरयोः चैतन्यरूपेण भेदे बाधकाभावः एवं च वेदान्तवाक्यैः सद्गुरूपदेशेन च सर्वेष्वपि भूतेषु येषां ब्रह्मबुद्धिरुत्पन्नाः ते जीवन्मुक्ताः इत्यर्थः। ननु जीवन्मुक्तः कः? यथा देहोऽहं पुरुषोऽहं ब्राह्मणोऽहं शूद्रोऽहमस्मीति दृढनिश्चयः तथा नाहं ब्राह्मणः न शूद्रः न पुरुषः किन्तु असङ्गः सच्चिदानन्दरूपः प्रकाशरूपः सर्वान्तर्यामी चिदाकाशरूपः अस्मीति दृढनिश्चयरूपः अपरोक्षज्ञानवान् जीवन्मुक्तः। ब्रह्मैवाहमस्मीत्यपरोक्षज्ञानेन निखिल कर्मबन्ध विनिर्मुक्तः स्यात्। कर्माणि कतिविधानि सन्ति इति चेत् आगामि संचित प्रारब्ध भेदेन त्रिविधानि सन्ति। ज्ञानोत्पत्त्यनन्तरं ज्ञानि देहकृतं पुण्यपापरूपं कर्म यदस्ति तदागामीत्यभिधीयते। संचितं कर्म किम्? अनन्तकोटिजन्मानां बीजभूतं सत् यत् कर्म जातं पूर्वार्जितं तिष्ठति तत् संचितं ज्ञेयम्। प्रारब्धं कर्म किमिति चेत् इदं शरीरमुत्पाद्य इहलोके एवं सुखदुःखादिप्रदं यत् कर्म तत् प्रारब्धं भोगेन नष्टं भवति। संचितं कर्म ब्रह्मैवाहमिति निश्चयात्मक ज्ञानेन नश्यति। आगामि कर्म अपि ज्ञानेन नश्यति। किंच आगामि कर्मणा नलिनीदलगत जलवत् ज्ञानिनां संबंधो नास्ति। किंच ये ज्ञानिनं स्तुवन्ति भजन्ति अर्चयन्ति तान् प्रति ज्ञानिकृतम् आगामि पुण्यं गच्छति। ये ज्ञानिनं निन्दन्ति द्विषन्ति दुःखप्रदानं कुर्वन्ति तान् प्रति ज्ञानिकृतं सर्वमागामि क्रियमाणं यदवाच्यं कर्म पापात्मकं तद्गच्छति। तथा चात्मवित् संसारं तीर्त्वा ब्रह्मानन्दमिहैव प्राप्नोति तरति शोकमात्मवित् इति श्रुतेः। तनुं त्यजं वाकाश्यां स्वपचस्य गृहे अथवा ज्ञान संप्राप्ति समये मुक्तो असौ विगताशयः इति स्मृतेश्च।